ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथो द्वितीयोऽध्याय। संजय उवाच त्वं तथा कृपया विश्वम् अश्रुपूर्णाकुलेक्षणं विशदन्तमिदं वाक्यम् उवाचो मधुसूदनः। ॐ श्रीभगवान् उवाच कूटस्थाकशलमिदं विषमे समुपस्थितम् अनार्यजुष्टम् असर्गम् अकीर्तिकरम् अर्जुन क्लैवं मासमगमा पार्थो न एतत् त्वयि उपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्ता उत्तिष्ठो परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन ईशोभिपति यत्स्वामी पूज्यहरैरीशूदन। अर्जुन उवाच गुरून् अहत्वा हि महानुभावेन श्रेयो भुक्त्यं भैक्षम्योऽपि इहो लोके हत्वा अर्थकामन् तु गुरून् इहो एव भुञ्जीयो भोगानुरुधिरोपदिग्धन् न च एतद् विद्मो करोतरणो गुरे यद्वा ययेम यदीवान् जयेयो यान एव हत्वा न जीविषमाते अवस्थितः प्रमुखे धातृराष्ट्रः। कार्पण्यदेशे बहुत स्वभाव पृच्छामि तं धर्मसुमूढो चेतः यत्श्रेयो सतनिश्चितं ब्रूहि तत् मे शिष्य ते अहं स्वाधि माम त्वं प्रपन्नम् न हि प्रपश्यामि मम अपोनुदत् यत्शोकम् उच्छोषणम् इन्द्रियाणाम् अव्याप्यो भूमौ अशोपत्नम् ऋध्वं राजं सुराणम् अपि चोधिपत्यम्। संजय उवाच एवमुक्तो हृषीकेशं गुडाकेशो परन्तपो न यत्संयीति गोविन्दं मुक्ततृष्णै बभूवः। तमुवाच हृषीकेशो प्रहोषणनिवो भारत सेनयोरुभयोर्मध्ये विशोदन्तमिदं वचः। श्रीभगवानुवाच अशोचाननो शोचस्त्वं प्रज्ञावादांश्च भाष्यसे गतासु न गतासुश्च नानुशोचन्ति पण्डितः। न ते वहं जातुनासं न त्वं मे जनाधिपः न चैव न भविष्यम् सर्वे वयमतो परम्। देहिनस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरो प्राप्ति धीरस्त्रो न मुहूर्ति। मात्रा स्पर्शस्तु कौन्तेय शीतोष्णो सुखो दुःखदः आगमापयिनो अनित्यस्त्वं स्थितिकस्य भारत। या हि नो व्यथयन्ते ते पुरुषं पुरुषर्षभो समो दुःखसुखं धीरं
सायमृतत्वा कल्पते ना सतो विद्यते भावो ना भावो विद्यते सतः उभयोरविदिष्टो हनन्तस्तनाय अनाय तत्त्वदर्शिभिः अविनाशी तु वद अविनाशी तु अविनाशी अविनाशी तु तद्विद्धि यनो सर्वम् इदं ततं विनाशनम् अवयस्वस्य न किश्चित् कर्तुमर्हति अन्तोऽन्तम् इमे देहा नितस्य उक्तो शरीरिणः अनाशिनाः अप्रमेयस्य तस्मात् इधौ ईदृशो भारत यायनं वेति हन्तरं याचयनं मन्यते हतम् उभौ तौ न विजिनीतन अयं हन्ति न हन्यते न जयते म्रियते वा कदाचिन् नयं भूत्वा भविता वा न भूयः अजो नित्वं शतोऽयं पुराण न हन्यते हनुमाने शरीरे वेदविनाशिनं नित्यं यायनमजो मोवयं कथं स पुरुषं पार्थ कं घातयति हन्ति कम् वासंसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो पराणि तथा शरीराणि विहाय जीर्णानि संयाति नवानि देहि नैनं छिद्यन्ति शस्त्राणि नैनं दहोति पावकः न चैनं क्लयोदन्त आपो न शोषयति मारुत अच्छेद्य अयम् आद्यः अयम् अक्लेद्यो अशेष एव च नित्यं सर्वगतास्थाणु अचलं अयं सनातनः अव्यक्तोऽयम् अचिन्त्य अयम् अविकार्य अयम् उच्यते तस्मात् एवो विदित्वा इदं ननुशोचितुम् अर्हसि अथो चैनं नित्यजातं नित्यो वा मनसे मृतं तथापि तं महाबाहो नैवं शुचितम् अर्हसि जातस्व हि ध्रुव मृत्युर्ध्रुवं जन्ममितस्य च तस्माद् परिहार्यर्थे न तं शुचितुम् अर्हसि अव्यक्तो दिनि अव्यक्तादीनि भूतानि व्यक्तं मधानि भारतम् अव्यक्तो निधनानेव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चित् दैनो माचर्यवद् वदति तथैव चानः आश्चर्यवचैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमबोधायोऽयं देहि सर्वस्व भारत तस्मात् सर्वाणि भूतानि न तं शुचितुम् अर्हसि सर्वो सधर्मोऽपि च अवेक्षो न विकम्पितुम् अर्हसि धर्मात् हि युद्धत् श्रेयत् अन्यत् क्षत्रियस्य न विद्यते यदृच्छया च उपपन्नानं सर्गोदरम् अपावृतं सुखेन क्षत्रिया पार्थो लभन्ते युद्धम् ईदृशम् अथो चेतोतमीमं धर्मं संग्रामं करिष्यसि ततो सधर्मकीर्तं च हित्वा पापोमवाप्स्यसि अकीर्तिं च योऽपि भूतानि कथयिष्यन्ति ते अभयं सम्भावितस्यो च अकीर्ति
मरणत् अतिरिच्यते भयाद्रानुदपरो तं मस्वं ते तं महारथः ये स्वं बहुमत भूत्वा यशोऽसि लाघवम् अवच्यवादनं च बहून् बोधिसन्ति तव ओहितः निन्दन्तो तव समार्थं ततो दुःखोत्तरं नु किम् हतो वा प्राप्नोषि सर्गं जित्वा भक्षसे महिं तस्मात् उत्तिष्ठ कौन्तेय यद्धाय कृतो निश्चय सुखे दुःखे समे कृत्वा लाभो लाभो जया जयौ ततो युद्धाय यशोनाम् एवं पापम् अवाप्स्यसि एषा ते विहिता संख्ये बुद्धिर्योगोऽतिमां शृणु बुद्धा युक्तो जया पार्थो कर्मबन्धं प्रहास्यसि न इह अभिक्रमनाशयस्ति कृतो वायं न विद्यते स्वल्पं योऽपि यस्य धर्मस्य त्रयते महतो भयात् व्यवसायात्मिकं बुद्धि एका इह कुरु नन्दन बहुशाखा हि अनन्ता च बुद्धायो अवोवसायिनम् यामुइमां पुष्पितं वचं प्रबोधन्तीं योऽविपश्चितः वेदवादरतपार्थोनाम् अनात् अस्ति इति वादिनः कामात्मनं सर्गपराः जन्म कर्म फलोप्रदं क्रियाविशेषो बहुलं भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया अपहृतं चेतसं व्यवसायात्मिकं बुद्धि समाधौ न विधीयते त्रैगुणविषयं वेदः निस्त्रैगुण्यभवोऽर्जुन निर्द्वन्द्वनित्यसत्त्वं निर्योगक्षमो आत्मवान् यवोनायर्थो उदोपाने सर्वतो संपुलोदके तवान् सर्वेषु वेदेषु ब्राह्मणस्यो बीजनतः कर्मण्योऽधिकारस्तेव फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते सङ्गहस्तो कर्मणि योगस्थो कुरु कर्माणि सङ्गं त्यक्तो धनञ्जय सिद्धौ सिद्धौ समो भूत्वा समोत्वा योगो उच्यते दूरेनो हवो परं कर्म बुद्धियोगो धनञ्जयो बुद्धौ शरणमन्निच्छ कृपाणो फलहेतवः बुद्धियुक्तो जहातिह उभे सुकृतो दुष्कृते तस्माद् यज्ञयजस्व योगो कर्मसु कौशलम् कर्मोज बुद्धियुक्ता हि फलं त्यक्तो मुनीषिणः जन्मो बन्धो विनिर्मुक्त पदं गच्छन्तु अनामयम् यदा ते महो कलिलं बुद्धिर्व्यतितरिष्यति तदा गन्थासि निर्वेदं श्रुतो वा श्रुतस्य च श्रुतिविप्रतिपन्नानते यदा स्थासति निश्चला समाधवचलं बुद्धिस्तदा योगमावाप्स्यसि अर्जुन उवाच स्थितप्रज्ञाशोकाभासा समाधिस्तस्य केशव स्थितधि किं प्रभाषत किमाशित व्रजेत किं श्रीभगवानुवाच प्रजाहति यदा कमन सर्वान् पार्थो मनोगतन् आत्मोनिवात्मनं तुष्ट स्थितिप्रज्ञस्तोद उच्यते दुःखेषु अनाधिग्नमनः
सुखेषु विगतस्प्रियः वितो भयो क्रोध स्तुधि मुनि उच्यते यत्सर्वोभि अनोभिस्नेहं तत् तत् प्राप्यो शुभाशुभं नाभिनन्दति न दृष्टि तस्य प्रज्ञाप्रतिष्ठितः यदा संहरते चयं कुरुमु अङ्गानीव सर्वस्व इन्द्रियार्थेभ्यो तस्य प्रज्ञाप्रतिष्ठिता विषाय विनिर्वर्तन्ते निराहारस्य देहिनः रसो वर्यं रसोपस्य परं दृष्टा निवर्तते यतो तयोऽपि कौन्तेय पुरुषस्य विपश्चितः इन्द्राणि प्रमाथीनि हरन्ति पशुभं मनः तानि सर्वाणि संयम्य युक्तवसितो मत्परः वसे हि यत्सेन्द्रियाणि तस्य प्रज्ञाप्रतिष्ठितः ध्यायत विषयानापुंस्वा स्वङ्गं तेषु उपोययते संयते कमत्क्रोधं अभिजायते क्रोधात् भवति सम्मोहात् स्मृति विभ्रमः स्मृतिभ्रंशं बुद्धिनाशत प्रणश्यति रागोद्वेगवियुक्तैतु विषयान् इन्द्रियोचरन् आत्मोवस्वै विधियात्मा प्रसादमधिगच्छति प्रसाद सर्वदुःखानां हुनिरसोपाजयते प्रसन्नचेतसो हासबुद्धि पर्योगतिष्ठते नास्ति बुद्धिर्युक्तस्वन् चायुक्तस्यो भावना न चाभवयतो शान्तिरशान्तिश्च कुतो सुखम् इन्द्रियाणां हि चारतं यन्मनोनुविधीयते तदस्व हरति प्रज्ञा वायुर्नाम वमिभासि वायुनाव इव अम्भोषि तस्माद् यस्यो महाबाहो निगृहीतानि सर्वस्वः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्व प्रज्ञाप्रतिष्ठितः यानिसि सर्वभूतानां तस्वं जगति संयमी या सम्यग्रति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानवं अचलापतिष्ठं समुद्रं या प्रविशन्ति यद्वत् कम्या प्रविशन्ति सर्वेश शान्तिं आपन्नति न कामकामी विहाय कामनं यः सर्वं पुंश्चरति निःस्पृहं निर्ममो निरहङ्कारो स शान्तिमधिगच्छति ईशा ब्रह्मणि स्थितिः पार्थो नैनं प्राप्यो विमोहति स्थितसमन्तकालेऽपि ब्रह्मा निर्वाणमिच्छति ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत् ॐ नमो भगवते वासुदेवाय।